श्रीरामरक्षास्तोत्र गणेशाय नमः ॐ अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य मूलकौशिकऋषि ശ്രീ സീതാരമചന്ദ്രോ ദുഃന്ദ സീതീമനുമാന കീലകം ശ്രീരാമചന്ദ്ര പ്രീത്യർ രാമരക്ഷാസ്ത്ര ജപേ അഥ ധ്യണം പദ്സനസ്തം പീതം വാസോവസാനം നവകലദ സ്ത്രം പ്രസന്നം വാമാരുുട സീതമലമോചനം നീരതാഭം നാടാകാരദിക്തം പതിമുരുജാ മണ്ഡണം രാമചന്ദ്രം रघुनाथस्य शतकोटिनि प्रवित्सरम् पूसां महापातकनाशनम् ध्यानिगत्परशामं रामं राजवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं ताति पाणिं नदनिर्बाणं पानिं नक्तं च रान्तं स्वलीलया च मा विर्भूतमजं विभुं रामरक्षापटेत्राज्ञापज्ञी सर्वकामदाम् शिरोमी राघव पातो भालम दशरथात्मज कौशल्य योध शो पातो विश्वामित्र प्रियश्रुती राणम पातो मकत्राता मुखम सौमित्री वत्सल जीमा विद्या निधी पातो कंठम भरत मंडित स्कंदव दिव्यायुधो पातो भुजो भग्नेश कार्मुक तरो सीतापती पातो हृदय जाम्बदग्नेजित मध्यम पातो खरद्वंसी नाभी जाम्बदाश्रय सुग्रीमेश कटी पातो सखिनी हनुमत प्रभू उरुरगुत्तम पातो रक्षकुल विनाशकृत जानुनी सेतुकृत पातो जगे दशमुकांतक पादो ખીલમ વપુ એમ પાપૈ ભુક્તિ મુક્તિ ચિંદ જગજ્જૈત્રેક મંતે રામ નામના વિરક્ષિત ધારેય વજ્રપચર નામેહતા લે જંગ ಮಾಹರ ಕ್ಷಿಖಿತ ಫಲಮೂಲ ಭಾತರೋ ರಾಮಣೋ ಶರಣ್ಯೋ ಸರ್ವ ಸತ್ವಾಂ ಶ್ರೇಷ್ಠನುಷ್ತು ಹಂರಘುತಮ ಆತ್ಮಸಜ್ಜನು విశస్పృావ రక్షణ రామో దారో కూర్ణ కౌసల్యో రఘుత్తమ వేదాంత వేద యజ్ఞేష పురుషోత్తమ జానీ వల్లభ శ్రీమాన్ ప్రమేయ పరాక్రమ ఇం జిత్యం మత రామం దుర్వాద श्यामं पद्माक्षं पीतवाससं नर वन्दी लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं दशरथतनयं दशरथतनयम् शान्तमूर्ति वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरता श्रीराम रामरणीराम राम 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 शरणं भव राम राम चरणो मनसा स्मरामि चरणो वचसा गृणामि गृह्णामि चरणो शिरसा नमामि चरणो शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्र स्वामी रामो मत्सखा रामचन्द्र सर्वस्वं मे रामचन्द्रो दयालुमाण्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरुतो मारुतिर्यस्य तं मन्देरन्

ं तर्जनं यमदूतानां राम रामेति तर्जनं रामो राजमणि सदा विजयते रामं रमेशं भजे रामेनाभियता निशाचरचमो रामाय तस्मै नमः रामाण् नास्ति परायणं परतरं रामस्य दास्योऽस्म्यहं रामे चित्तलय सदा भवतु मे भो राम मामुद्धर राम रामे रामेति रामेति रमे रामेति मनोरमे शास्त्रनाम तत् राम नाम वरानने इति श्री भूद कौशिक विरचितं श्री राम रक्षा स्तोत्रं सम्पूर्णं की सीताराम चंद्र अर्पणमस्तु श्री संसार संगे बहुशील लोमी कृपा करी रे रघुराज प्रारब्धमाजे सहसाटलेन तुजवीन रामा मज कण्ठवेन मनहे विकारी स्थिरता नये रे त्याचि निसङ्गे भ्रमते भले रे अपूर्वकार्या मनः विटेना तुजवीन रामा मज कण्ठवेन माया प्रपञ्चे बहुपुन्तलोरे विशाव्याधिमधिपादलोरे देहाभिमाने अतिराभवेत् विन रामत्कण्ठवेना दारिद्र्यदुःखे बहु कष्टलोमि संसारमाये तज्गुणी Thank you. औरात्रधन्दा करिता पुरेण प्रारब्धयोगे मजराघवे भवदुःखमाजे गदिना तु जीनरामामजकण्ठवेण तीर्थ बहु दुःखवाटे विषयान्तरि रा टे तो स्वीतमाजने मजला कलेन तुझ बी नाम कंटवे नी को आलोक साहो स्त्रिपुत्र स्वपनात जीवन ऐसे कलों मनहे विटेन ुज विन रामा मज कण्ठवेना असत्य वाक्यानि मुकाचलो अदत्त दोषे दो बुडालो अपूर्वकर्णी कस्यावेना तुज विन रामा मज कण्ठवेना अब्रह्मूर्ति तरी प्रेम मनिठ सेना तुझवी न रामा मज कंहवेना विश्रांती देही अनुमात्र नाही कोळा भीमाने पडलो प्रवाहि अशांतूनी दूर कधी कळेना तुझवी जै जनानि मज आळवे प्रपञ्च पाशात् चिडूबिले स्वहितमाझे मजलादिसेना तुजवि रामा मज, मज कंठवेना नरदे जला अनाथ प्रभु प्रभुचिदाता मीमू श्रीराम श्रीराम प्रभुरा श्रीराम श्रीरामचन्द्रकृपालुभजमन् श्री हरण दारुणम् नवकञ्जलोचनकञ्जमुखकर कञ्जपदकञ्जारुणं कन्दरपगणित अमित च विनव नीलनीरजसुन्दरम् पटपीतमान उतडितरुचि सुचि नौमि जनकसुतावरं भजुदीनबन्धुदिनेशदानव दैत्यवंशनिकन्दनं रघुनन्दानम् कन्दकौशल चन्द दशरथनन्दनं शिरमुकुटकुण्डलतिलकचारु उदारु अङ्गविभूषणम् अजानुभुजरचापधर सङ्ग्रामजितखरदूषणम् इति वदति तुलसीदा स शङ्कर शेषमुनिमनरञ्जनं मम हृदय कुञ्जनिवास कुरु कामादि खलदलगञ्जनं मिलहि सोवरो सहज सुन्दर सावरो करुणा निधान सुजान स्नेहु तरावरो यहि भ्राति गौरी असि ससुनि सिय सहि तह्यहर शिली तुलसी भवानी पूज्य पुनि पुनि मुदितमन मंदिर चली मुदित मन मन्दिर चलि मुदित मिर जानी गौरी अनुकूल सिया हि हर्षु जाय काहि मंजुल मंगल मूल बाम अंगन फरकन लागे सियावर पर रामचन्द्र के जय पवन सुत हनुमान की जय उमापति महादेव की जय